శ్రీ రామచంద్రాయ నమ ఈరోజు మనం వాల్మీకి రామాయణం అయోధ్యాకాండలోని డెబ్భై ఒకటవ సర్గ గురించి తెలుసుకుందాం ఈ సర్గ పేరు అయోధ్య గమనం ఈ సర్గలో భరతుడు కేకే రాజ్యం రాజధాని అయినటువంటి రాజగృహం నుండి బయలుదేరి అయోధ్యకు చేరే మార్గంలో ఏ ఏ నగరాల మీదుగా వెళ్ళాడు ఏ ఏ నదులను దాటాడు అనే వివరాలు చాలా విపులంగా ఇవ్వబడ్డాయి అయోధ్య నుండి భరతుని వద్దకు వచ్చిన దూతలు వేగంగా చేరాలనే తొందరలో పలు పర్వతాలు కొండలు వాటిని దాటి వచ్చారు కానీ భరతుడు చతురంగ బలాలతో రథంపై బయలుదేరడం వల్ల వెడల్పైన మార్గంలోనే ప్రయాణం చేశాడు అందువల్ల అతడు ఎనిమిదవ రోజు ఉదయం అయోధ్య నగర సమీపానికి చేరాడు దూరం నుంచే భరతుడు అయోధ్యను చూసి తన సారథితో నగరం అంతా పాడుబడిన అరణ్యం వల్లే కనబడుతోంది సూర్యోదయం అయినా కూడా నగరంలో ఎక్కడా సందడి లేదు కారణం ఏమై ఉండవచ్చు నాకు మాత్రం అశుభ సూచకాలు అలాగే అపశకునాలు కనబడడం వల్ల ఏదో తీరని కీలుడు సంభవించినట్లుగా అనిపిస్తోంది కారణం తెలియకపోయినా కానీ నా మనసు ఎందుకో బాధపడుతోంది అని చెప్పేసి నగరంలోకి ప్రవేశించాడు తర్వాత తన సారథితో ఓ సారథి మహారాజులు మరణించినప్పుడు ఏర్పడే పరిస్థితుల గురించి నేను గతంలో విన్నాను అటువంటి చిహ్నాలు నాకు ఇక్కడ కనబడుతున్నాయి అని చెప్పేసి భరతుడు దీన తల తలవంచుకుని తన తండ్రి మందిరంలోకి ప్రవేశించాడు ఈ సర్గంలో మొత్తం నలభై ఆరు శ్లోకాలుంటాయి ఆ శ్లోకాలను మనం ఇప్పుడు పారాయణ చేద్దాం శ్రీమద్ రామాయణే అయోధ్యాకాండే ఏక సప్తతి తమ సర్గ అయోధ్యాగమనం సప్రాంగ్ఖో రాజగృహాత్ अभिनिर्याय राघवः ततः सुदा मां द्युतिमान् सन्तीर्यावेक्ष्यतां नदीं हलादिनीं दूरपारां च प्रत्यक्स्रोतस्तरङ्गिणीं शतद्रूमातरच्छ्रीमान् नदीमिक्ष्वाकुनन्दनः येलाधाने नदीं तीर्त्वा प्राप्य चापरपर्पटान् शिलामा कुर्वतीं तीर्त्वा आग्नेयं शल्यकर्तनं सत्यसन्धः शुचिश्रीमान् प्रेक्षमाणः शिलावहाम् अत्ययात्समः शैलान् वनं चैत्ररथं प्रति सरस्वतीं च गङ्गां च युग्मेन प्रतिपद्य च उत्तरं वीरमत्स्यानां भारुण्डं प्राविशद्वनम् वेगिनीं च कुलिङ्गाख्यां ह्लादिनीं पर्वतावृतां यमुनां प्राप्य सन्तीर्णो बलमाश्वासयत्तदा शीतीकृत्य तु गात्राणि क्लान्तानाश्वास्य वाजिनः तत्र स्नात्वा च पीत्वा च प्रायादादाय चोदकं राजपुत्रो महारण्यं अनभीक्ष्णोपसेवितं भद्रो भद्रेण यानेन मारुतः खमिवात्ययात् भागीरथीं दुष्प्रतराम् अंशुधाने महानदीं उपायाद्राघवस्तूर्णं प्राग्वटे विश्रुते पुरे सगङ्गां प्राग्वटे तीर्त्वा समायात्कुटिकोष्ठिकाम् सबलस्तां समाया समायाधर्मवर्धनं तोरणं दक्षिणार्धेन जम्बूप्रस्थमुपागमत् वरुधं च ययौ रम्यं ग्रामं दशरथात्मजः तत्र रम्ये वने वासं कृत्वासौ प्राङ्मुखो ययौ उद्यानं बुज्जिहानायाः प्रियकायत्र पादपाः शालांस्तु प्रियकान् प्राप्य शीघ्रानास्थाय वाजिनः अनुज्ञाप्याथ भरतो वाहिनीं त्वरितो ययौ वासं कृत्वा सर्वतीर्थे तीर्त्वा चोत्तानिकां नदीं अन्या नदीश्च विविधाः पार्वतीयैस्तुरङ्गमैः हस्तिपृष्ठकमासाद्य कुटिकामत्यवर्तत तथा रचनरव्याघ्रो लौहित्ये सकपीवतीं एकसाले स्थाणुमतीं विनते गोमतीं नदीं कलिङ्गनगरे चापि प्राप्य सालवनं तदा भरतः क्षिप्रमागच्छत् सुपरिश्रान्तवाहनः वनञ्च समतीत्याशु शर्वर्यामरुणोदये अयोध्यां मनुना राज्ञा निर्मितां सन्ददर्शः तां पुरीं पुरुषव्याघ्रः सप्तरात्रोषितः पथि अयोध्यामग्रतो दृष्ट्वा सारथिं वाक्यमब्रवीत् एषा नातिप्रतीता मे पुण्योद्याना यशस्विनी अयोध्या दृश्यते दूरात् सारथे पाण्डुमृत्तिका यज्वभिर्गुणसम्पन्नैः ब्राह्मणैर्वेदपारगैः भूयिष्ठमृद्धैराकीर्णा राजर्षि परिपालिता अयोध्यायां पुरा शब्दः श्रूयते तु मुलो महान् समन्तान्नरनारीणां तमद्य न उद्यानानि च सायाह्ने क्रीडित्वोपरतैर्नरैः समन्तात्परिधावद्भिः प्रकाशन्ते ममान्यथा तान्यद्यानुरुदन्तीव परित्यक्तानि कामिभिः अरण्यभूतेव सारथे प्रतिभाति मे न नैर्दृश्यन्ते न च वाजिभिः निर्यान्तो वाभियान्तो वा, वा नरमुख्या यथा पुरम् उद्यानानि पुरा भान्ति मत्तप्रमुदितानि च जनानां रतिसंयोगेष्वत्यन्तगुणवन्ति च तान्ये तान्यद्य पश्यामि निरानन्दानि सर्वशः स्रस्तपर्णैरनुपथं विक्रोशद्भिरवि द्रुमैः नाद्यापि श्रूयते शब्दो मत्तानां मृगपक्षिणां संरक्तां मधुरां वाणीं कलं व्याहरतां बहू चन्दनागरुसम्पृक्तो धूपसम्मूर्च्छितोऽतुलः प्रवातिपवनः श्रीमान् किन्नुनाद्य यथा पुरं भेरीमृदङ्गवीणानां कोणसङ्घट्टितः पुनः शब्दो विरतः सदा दीनगतिः पुरा अनिष्टानि च पापानि पश्यामि विविधानि च निमित्तान्यमनोज्ञानि तेन सीदति मे मनः सर्वथा कुशलं सूत दुर्लभं मम बन्धुषु तथा ह्यसति सम्मोहे हृदयं सीदतीव मे विषण्णः श्रान्तहृदयः त्रस्तः संलुलितेन्द्रियः भरतः प्रविवेशासु पुरीमिक्ष्वाकुपालितां द्वारेण वैजयन्तेन प्राविशत् श्रान्तवाहनः द्वात्सैरुत्थाय विजयं पृष्ठस्थैः सहितो ययौ सत्त्वेनेकाग्रहृदयो द्वात्स प्रतच्यतं जनम सूतम अश्वते क्लाता अब्रवीत त्र राघव किमहया नीता कारणेन विना नघ अशुभाशंकृद शील च पततीवता नो यादृश पूर्व नृपती विनाशने आकारां सर्वान् इह पश्यामि सारथे सम्मार्जनविहीनानि परुषाण्युपलक्षये असंयतकवाटानि श्रीविहीनानि सर्वशः बलिकर्मविहीनानि धूपसम्मोदनेन च अनाशितकुटुम्बानि प्रभाहीनजनानि च अलक्ष्मीकानि पश्यामि कुटुम्बिभवनान्यहम् अपेतमाल्यशोभानि ह्यसं मृष्टाजिराणि च देवागाराणि शून्यानि न च भान्ति यथा पुरं देवतार्चाः प्रविद्धाश्च यज्ञगोष्ठ्यस्तथाविधाः माल्यापणेषु राजन्ते नाद्यपण्यानि वा तथा दृश्यन्ते वणिज्योप्यद्य न यथा पूर्वमत्र वै ध्यानसंविघ्नहृदया नष्टव्यापारयन्त्रिताः देवायतनचैत्येषु दीनाः पक्षिगणास्तथा मलिनं च श्रुपूर्णाक्षं ध्यानपरं कृशं सस्त्रीपुंसं च पश्यामि जनमुत्कण्ठितं पुरे इत्येवमुक्त्वा भरतः सोतं तं दीनमानसः तान्यरिष्टान्ययोध्यायां प्रेक्ष्य राजगृहं ययौ तां शून्यशृङ्गाटकवेश्मरथ्यां रजोरुणद्वारकवाटयन्त्राम् दृष्ट्वा पुरीमिन्द्रपुरप्रकाशां दुःखेन सम्पूर्णतरो बभूव बहूनि पश्यन्मनसो प्रियाणि यान्यन्यदा नास्य पुरे बभूवुः अवाक्षिरा दीनमना न हृष्टः पितुर्महात्मा प्रविवेशवेश्म इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे एकसप्ततितमः सर्गः